अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखाः वार्ताः। सिन्दूराभियानस्य अनन्तरं प्रशासनेन अद्य आकारितं सर्वदलीयम् उपवेशनम्। पाकिस्तानस्य अथ पाकाधिकृतकश्मीरस्य आतङ्किकेन्द्राणि आलक्ष्य कृतस्य कार्याचरणस्य विवरणं तत्र प्रकाशयिष्यते। ऑपरेशन सिन्दूर इत्याख्यस्य अभियानस्य अनन्तरं गृहमन्त्री अमित शाहः सीमवर्ति राज्यानां मुख्यमन्त्रिभिः अथ आरक्षिमहानिदेशकैः सह कृतवान् समीक्षोपवेशनम्। तत्रैव नागरिकसुरक्षायै देशस्य विभिन्नभागेषु अभवत् अन्धकारावृतः सुरक्षाभ्यासः। अद्य प्रभृति द्विदिवसीयायां भारतयात्रायाम् आगतः ईरान देशस्य विदेशमन्त्री स्वसमकक्षीयेण डॉक्टर एस जयशंकरेण सह कुर्यात् द्विपक्षीयां वार्तां। राष्ट्रपतिपदासीनां द्रौपदी मुर्मु वर्याम् अपि सम्मिलेत् असौ। नेशनल हेराल्ड इत्येतस्मिन् प्रकरणे दिल्ल्याः राउज एवेन्यू न्यायालये अद्य भवेत् वादश्रवणम्। सोनिया गांधी, राहुल गांधी इत्येतौ समेत्य अन्यपक्षीयाणाम् अपि कथनं श्रुतं भवेत्। पुतिन इत्येतस्य आदेशस्य अनन्तरं यूक्रेन देशेन सह त्रिदिवसीयः संघर्षविरामः अनुमतः। रष्या देशेन अपि यूक्रेन पक्षतः एतादृशम् एव अस्ति काङ्क्षितम्। पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य प्रतीकारे भारतेन आचरितस्य सिन्दूराभियानस्य चर्चा विश्वस्मिन् जायमाना अस्ति। प्रधानमन्त्री यत्र सेनायाः अदम्य साहसं शौर्यं च प्रशंसितवान्, तत्रैव रक्षामन्त्री अपि सैन्यबलानां कार्यपद्धतिं सगर्वं ख्यापितवान्। 25 निमेषान् यावत् प्रवर्तमाने अभियाने अथ संघर्षावधौ पाकिस्तानस्य अथ पाकाधिकृतकश्मीरस्य 9 आतङ्किकेन्द्राणि भारतीयसेनया तत्र ध्वस्तीकृतानि। तावत् एतस्मिन्नेव विषये केन्द्रप्रशासनेन अद्य 11 वादने सर्वदलीयम् उपवेशनम् आकारितम् अस्ति, यस्मिन् सर्वाणि अपि राजनीतिकदलानि सहभागार्थं सूचितानि सन्ति। एतस्मिन् हि उपवेशने प्रशासनद्वारा पाकिस्ताने आतङ्कवादिनः विरुध्य प्रवर्तमानस्य सिन्दूर इत्याख्यस्य अभियानस्य विषये विस्तृतसूचनाः प्रदास्यन्ते इति। पहलगाम क्षेत्रे सञ्जातस्य आतङ्कवाद्याक्रमणस्य अनन्तरं पाकिस्तानाधिकृते जम्मूकश्मीरे आतङ्कवादिनां स्थलानि लक्ष्यीकृत्य भारतीयसेनया आक्रमणं कृतम्। एतदनन्तरं केन्द्रीय गृहमन्त्री अमित शाहः पाकिस्तान नेपाल सीमवर्ति राज्यानां मुख्यमन्त्रिभिः आरक्षिमहानिदेशकैः मुख्यसचिवैः च समं सुरक्षास्थितेः समीक्षां कृतवान्। अत्र समीक्षोपवेशने जम्मूकश्मीर लद्दाखयोः उपराज्यपालौ, उत्तरप्रदेशोत्तराखण्ड पञ्जाब राजस्थान गुजरात पश्चिमबङ्गाल राज्यानां मुख्यमन्त्रिणः अथ सिक्किम प्रशासनस्य प्रतिनिधयः दृश्यश्रव्यप्रणालिकया सम्मिलिताः अभवन्। सहैव केन्द्रीय गृहसचिवः, निदेशकः, सूचनाभिकरणं, सीमसुरक्षाबलं, केन्द्रीयौद्योगिकसुरक्षाबलानां महानिदेशकान् समेत्य केन्द्रीय गृहमन्त्रालयस्य वरिष्ठाधिकारिणः अपि अत्र उपवेशने उपस्थिताः आसन्। अत्रान्तरे गृहमन्त्री अमित शाहः कथितवान् यत् देशं प्रति कुदृष्टिं स्थापयद्भ्यः मुखभञ्जनकरं प्रत्युत्तरं प्रदास्यते। असौ एतदपि उक्तवान् यत् ऑपरेशन सिन्दूर इत्येतत् आक्रमणाभियानम् आतङ्कवादं विरुध्य मोदीप्रशासनस्य शून्यसहननीतिपरिचायकमस्ति, यद्धि सकलमपि विश्वं पश्यति। एकतः ऑपरेशन सिन्दूर इत्येतस्य अभियानस्य भयेन भीतः पाकिस्तानदेशः चिन्तितः अस्ति। तत्रैव भारते विशेषतः जम्मूकश्मीरे उत्साहमयं वातावरणमस्ति। पहलगामक्षेत्रे यत्र एप्रिल मासस्य 22 दिनाङ्के आतङ्क्याक्रमणं सञ्जातमासीत्,
तत्र जनाः उत्साहं प्रदर्शितवन्तः। तावत् श्रीनगरस्य लालचौक इत्यत्र अपि आतङ्किनां विरोधे प्रहारानन्तरं जनेषु महान् उत्साहः दृष्टिङ्गतः। भारत-पाकिस्तान-देशयोः मध्ये जायमाने संघर्षमध्ये देशस्य 25 राज्यानाम् अथ केन्द्रशासितप्रदेशानां च 44 नगरेषु 12 निमेषान् यावत् ब्लैकआउट एक्सरसाइज इत्येतस्य अन्धकारावरणस्य अभ्यासः कृतं गतः। गृहमन्त्रालयेन एतानि नगराणि सिविल डिफेन्स डिस्ट्रिक्ट इत्येतदनुगुणं सूचीबद्धानि कृतानि सन्ति। एतानि हि नगराणि सामान्यप्राशासनिकजनपदेभ्यः पृथक् सन्ति। इतः पूर्वम् उक्तेषु 44 नगरेषु युद्धावधौ सुरक्षोपायान् अवलम्ब्य मॉकड्रिल इत्येतस्य अपि अभ्यासः कृतं गतः। अत्रान्तरे जनाः, कर्मचारिणः, छात्राः प्रशिक्षिताः यत् ते आपत्काले कथं सुरक्षोपायान् आचरेयुः, जीवनं च रक्षयेयुः। अवधेयं यत् सिविल डिफेन्स डिस्ट्रिक्ट एतानि नगराणि संवेदनशीलताधारेण स्तरत्रये विभाजितानि सन्ति। तावत् गृहमन्त्रालयेन मे मासस्य 5 दिनाङ्के सर्वाणि अपि उक्तानि राज्यानि मॉकड्रिल इत्येतस्य सुरक्षाभ्यासस्य आयोजनाय आदिष्टानि आसन्। ईरान देशस्य विदेशमन्त्री अब्बास अराग्ची इत्येषः अद्य नवदिल्ल्यां भारत-ईरान देशयोः मध्ये आयोज्यमानस्य 20तमस्य संयुक्तायोगोपवेशनस्य सहाध्यक्षतां कुर्यात्। विदेशमन्त्रालयेन प्रकाशिते एकस्मिन् वक्तव्ये प्रतिपादितं यत् भारत-ईरान मैत्रीगते सन्धौ हस्ताक्षरस्य 75तमवर्षपूर्तिः अस्ति। अथ एतदवसरे आयोज्यमाने संयुक्तायोगोपवेशने द्वयोः देशयोः मध्ये मिथः हितप्रकरणेषु द्विपक्षीयसम्बन्धेषु सुदृढताम् आपादयितुं देशद्वयेन समीक्षा करिष्यते। ध्येयं यत् गतवर्षे ऑगस्ट मासे पदभारग्रहणानन्तरम् ईरान देशस्य विदेशमन्त्रिणः एषा प्रथमा भारतयात्रा अस्ति। निजयात्रावधौ अराग्ची इत्येषः विदेशमन्त्रिणं डॉ एस जयशंकरं सम्मिल्य द्विपक्षीयां मन्त्रणाम् अपि कुर्यात्। भारत-पाकिस्तान सीमयोः वर्धमानं सैन्यसंघर्षं निध्याय ब्रिटेन देशस्य विदेशकार्यालयः स्वीये यात्रापरामर्शे परिवर्तनं कृतवान्। अत्र ब्रिटिश नागरिकाः परामृष्टाः यत् ते भारत-पाकिस्तानान्ताराष्ट्रियसीमातः 10 किलोमीटर मिते क्षेत्रे कथमपि यात्रां नैव कुर्वन्तु। तावत् सद्यः प्रकाशिते नूतनपरामर्शे ब्रिटिश नागरिकाः विशेषतया प्रोक्ताः यत् ते जम्मूकश्मीरस्य संवेदनशीलक्षेत्रेषु यथा पहलगाम, गुलमर्ग, सोनमर्ग, श्रीनगर, जम्मू श्रीनगर राष्ट्रियराजमार्गेषु यात्रां नैव कुर्वन्तु इति। ध्येयं यत् ब्रिटिश प्रशासनेन उक्तपरामर्शः भारतेन कृतस्य ऑपरेशन सिन्दूर इत्येतस्य आक्रमणाभियानस्य अनन्तरं प्रकाशितः अस्ति, यत्र भारतीयवायुसेना पाकिस्तानस्य आतङ्कवादीनां स्थलानि लक्ष्यीकृत्य आक्रमणं कृतवत्। एतस्य सैन्याक्रमणस्य अनन्तरं द्वयोः देशयोः मध्ये भूयोऽपि स्थितिः गम्भीरा अस्ति। तत्रैव सिंगापुरदेशस्य विदेशमन्त्रालयेन अपि निजनागरिकाः अनावश्यकं जम्मू-कश्मीर-पाकिस्तानयोः यात्रायै निषिद्धाः सन्ति। अत्रान्तरे भारतस्य विदेशमन्त्रालयेन अपि पर्यटकाः निवेदिताः यत् ते आधिकारिकदिशा निर्देशान् पालयन्तु, अथ कथमपि यात्रायाः पूर्वं स्थानीयप्रशासनतः, दूतावासतः च सूचनाः प्राप्नुवन्तु इति। केन्द्रीय रक्षामंत्री राजनाथ सिंहः ह्यः बीआरओ इति सीममार्गसङ्घटनस्य स्थापनादिवससमारोहं सम्बोधितवान्। असौ तत्र उक्तवान् यत् प्रधानमन्त्रिणः मोदिनः मार्गदर्शने भारतीयसेनया सर्वेषां भारतवासिनां मानम् अभिवर्धितम्। भारतीयसैन्यबलेन स्वीयशौर्यस्य पराक्रमस्य च परिचयं प्रददता नूतनः इतिहासः रचितः। भारतीयसैन्यबलेन तावत् सतर्कतापूर्वकं स्थितिं च समीक्ष्य कठोरप्रहारः कृतः। यानि लक्ष्यानि निश्चितानि तानि एव सेनया ध्वस्तीकृतानि। तत्रत्य कश्चन अपि सामान्यनागरिकः यथा प्रभावितः न स्यात् तथा अवधानं भारतीयसैन्यबलेन कृतम्। एतत् सर्वं भाषमाणः रक्षामन्त्री सैन्यबलेभ्यः अधिकारिभ्यः प्रधानमन्त्रिणे च साधुवादवचांसि प्रकाशितवान्।
हमारे प्रधानमंत्री जी के मार्गदर्शन में हमारे भारत की सेना ने हम सभी भारतवासियों का मस्तक ऊंचा किया। कल रात हमारी भारतीय सेनाओं ने अपने अद्भुत शौर्य और पराक्रम का परिचय देते हुए एक नया इतिहास रच दिया है। साथियों, भारत की सेना ने सटीकता, सतर्कता और संवेदनशीलता के साथ कार्रवाई की है। हमने जो लक्ष्य तय किए थे उन्हें ठीक समय तय योजना के अनुसार सटीकता से उन्होंने ध्वस्त किया है और किसी भी नागरिक ठिकाने, सिविलियन पॉपुलेशन को जरा भी प्रभावित न होने देने की संवेदनशीलता भी हमारी सेना ने दिखाई है। उदाहरणं विज्ञापितवान्। असौ स्मारितवान् वयं तानेव मारितवन्तः। सटीकता, सतर्कता और मानवीयता ने दिखाई है, जिसके लिए मैं हम और सेना को संपूर्ण संबल प्रदान करने के लिए अपने प्रधानमंत्री माननीय नरेंद्र मोदी जी को भी मैं साधुवाद देता हूं। हमने हनुमान जी के उस आदर्श का पालन किया है जो उन्होंने अशोक वाटिका उजाड़ते वृद्धाः भवेयुः। वस्तुतः एतस्मिन् अवैध धनशोधन प्रकरणे दिल्ल्याः राउज़ एवेन्यू न्यायालये वादश्रवणम् अद्य भवेत्। वादश्रवणावधौ तावत् न्यायालयः एतत् सुनिश्चितं कुर्यात् यत् आरोपिणः विरुध्य प्राथमिकीनां पञ्जीकरणं समारब्धव्यम् उत न। रशिया देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्येतस्य आदेशस्य अनन्तरं रशिया यूक्रेन देशयोः मध्ये त्रिदिवसीयः युद्धविरामः प्रवर्तितः अस्ति। पुतिन् इत्येषः विक्ट्री डे इत्येतस्य अवसरे आचर्यमाणं समारोहं ध्यात्वा अस्थायी युद्धविरामस्य घोषणां कृतवान्। युद्धविरामः अद्य रात्रौ 9:00 प्रवर्तितः स्यात्। एतस्मिन् समारोहे चीनदेशस्य, ब्राजील्देशस्य राष्ट्राध्यक्षान् समेत्य 29 देशानां नेतारः सम्मिलिताः भवेयुः इति अनुमीयते। भारतस्य निकषैकदिवसीय क्रिकेट क्रीडायाः नायकः रोहित शर्मा निकष क्रिकेट स्पर्धायाः संन्यासं घोषितवान्। असौ इंस्टाग्राम इत्यत्र सामाजिकेन पटलमाध्यमेन निकष क्रीडातः स्वीयसंन्याससूचनां प्रकाशितवान्। जनान् प्रति च असौ आभारं प्रकटितवान्। तावत् अन्ताराष्ट्रीय क्रिकेट परिषदः अध्यक्षः जयशाहः सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् निकष क्रिकेट स्पर्धायां कुशलनेतृत्वाय प्रशंसकान् निजभव्यप्रदर्शनबलेन प्रभावितकुर्वते रोहितशर्मणे धन्यवादः। प्राङ्गणात् बहिः च भविष्यायोजनाभ्यः भवते शुभकामनाः इति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।